वन्दे संस्कृतमातरं सर्वेभ्यः सुप्रभातं स्वस्य श्री शुभकृत् नाम संवत्सरस्य चैत्रशुक्लपञ्चम्याः बुधवासरस्य तदनु द्वाविंशत्युत्तरद्विसहस्रतमवर्षस्य एप्रिल् षष्टदिनाङ्कस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम् इयं संस्कृतभारती तेलङ्गाणा सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका साई सरस्वती वार्तासम्पादकः सामलमोहनः अद्यतनवार्ताः प्रपञ्चे विद्यमानाः नवनवतिप्रतिशतं जनाः प्रदूषितवायुम् एव घ्रात्वा जीवन्ति वायुप्रदूषणकारणेन प्रतिवर्षे सप्ततिलक्षजनाः मृताः भवन्ति तस्मात् अग्रे शिलाज इन्धनानां विनियोगः न्यूनीकरणीयः इति

भारत अधिशस्य समरक्षण विषये विदेशी संबंधानाम विषये च असत्य प्रचारम कुरवती ही स्वदेशशस्य अष्टादश पाकिस्थानस्य चतस्रह आहत्या द्वाविन्शती YouTube वाहिनी ही केंद्र सर्वकारह यह निशेधितवान आसीत। इंडिगो समसायाह संस्थापक हर राकेश गंगवाल महोदय पूर्वम् ऐ ऐ टि कान्पूर् विश्वविद्यालये पठितवान् आसीत् अतः एषः महोदयः स्वस्य विश्वविद्यालयाय ह्यः शतकोटिरूप्यकाणि दक्षिणारूपेण समर्पितवान् आसीत् एतेन धनेन विश्वविद्यालयः अग्रे पञ्चशतं शय्यात्मकं वैद्यालयम् एकं निर्मास्यति इति आन्ध्रप्रदेशे जम्बीराणाम् उत्पादनम् अस्मिन् वर्षे न्यूनतया अभवत् इत्यनेन कारणेन जम्बीराणां मूल्यं दिनदिनम् दिन अभिवर्धते गूडूरुविपण्यां ह्यः एक, केजी एक के जी जम्बीराणि अशीत्यधिक एकशतरूप्यकैः विक्रीतानि आसन् तेलङ्गाणायाः सर्वजनपदानां महिलानाम् अपेक्षया भाग्यनगरीयमहिलाः आत्याधिकतायास आक्षराहासंति इति काउंसिल फर सोशल डेवलपमेंट संस्था परिषेइलनम कृतवा यह सूचितवती हरिजनानाम उदाहरणाये कार्यम कृतवतह बाबू जगजीवन राम महोदय से जन्मदिवस अस्य अवसरे यह भाग्यनगरस्य निजाम कलाशालायाम संचालिते एकस्मिन कार्यक्रमे मंत्री कोपुल ईश्वर महोदयह भागं गृहीत्वा जग्जीवन् राम् महोदयाय पुष्पमालां समर्प्य श्रद्धाञ्जलिं प्रकटितवान् आसीत् इति वार्ताः अद्यतनं सुभाषितम् अलब्धमीहेद्धर्मेण लब्धं यत्नेन पालयेत् पालितं वर्धयेत् नीत्या वृद्धं पात्रेषु निक्षिपेत् भावः स्वस्मै आवश्यकं धनं धर्ममार्गेण सम्पादयेत् सम्पादितं धनं प्रयत्नेन संरक्षयेत् संरक्षितधनसम्पदः नीत्या संवर्धयेत् संवर्धितधनसम्पदः योग्येभ्यः जनेभ्यः समर्पयेत् इति अस्तु श्वः प्रभाते नूतनवार्ताभिस्सह पुनर्मेलिष्यामः तावत्पर्यन्तं मङ्गलं भवतु धन्यवादाः संस्कृतस्य सेवनं कुरु संस्कृताय जीवनं कुरु